ॐ योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतां प्रवरमुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ॐ योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतां प्रवरमुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ॐ योगेन चित्तस्य पदेन वाचा मलं शरीरस्य च वैद्यकेन योपाकरोतां प्रवर।